ॐ श्री गणेशाय नमः। अथ श्री विष्णु अष्टोत्तरशतनामस्तोत्रम्। श्री परमात्मने नमः। ॐ अष्टोत्तरशतं नाम्ना विष्णुरतुलतेजसः यस्य स्मरणमात्रेण नरो नारायणो भवेत्। विष्णुर्जिष्णुर्वषट्कारो देवदेवो वृषा कपिः दामोदरो दीनबन्धु रादिदेवो दिवे स्तुतः। पुण्डरीकः परानन्दः परमात्मा परात्परः परशुधारी विश्वात्मा कृष्णः कलिमलापः कौस्तुभोद्भासितो रस्को नरो नारायणो हरिः। हरो हरप्रियः स्वामी वैकुण्ठो विश्वतोमुखः ऋषिकेशो प्रमेयात्मा वराहो धरणीधरः वामनो वेदभक्ता च वासुदेवः सनातनः। रामो विरजो रावणारी रमापतिः वैकुण्ठवासी वसुमान् धनदो धरणीधरः। धर्मेशो धरणीनाथो ध्येयो धर्मभृताम्बरः सहस्रशीर्षा पुरुषः सहस्राक्षः सहस्रपात् स्वर्गः सर्ववित्सर्वः शरण्यः साधुवल्लभः कौसल्यानन्दनः श्रीमान् राक्षसः कुलनाशकः जगत्कर्ता जगद्धर्ता जगज्जेता जनार्तिः जानकीवल्लभो देवो जयरूपो जलेश्वरः क्षीराब्धिवासी क्षीराब्धि तनया वल्लभस्तथा शेषसायी पन्नागा रिवाहनो विष्टरस्रवः माधवो मथुरानाथो मुकुन्दो मोहनाशनः दैत्यारिः पुण्डरीकाक्षो यच्युतो मधुसूदनः सोमसूर्याग्निनयनो नृसिंहो भक्तवत्सलः नित्यो निरामयः शुद्धो वरदेवो जगत्प्रभुः हयग्रीवो जितो रिपु रूपेन्द्रो रुक्मिणीपतिः सर्वदेवमयः श्रीशः सर्वाधार सनातनः सौम्यः सौम्यप्रदः स्रष्टा विश्वक्षेनो जनार्दनः यशोदातनयो योगी योगशास्त्रपरायणः रुद्रात्मको रुद्रमूर्तिः राघवो मधुसूदनः इति ते कथितं दिव्यं नाम्नाष्टोत्तरशतं सर्वपापहरं पुण्यं दिव्योरतुलतेजसः दुःखदारिद्र्योर्दुर्भाग्यनाशनं सुखवर्धनं सर्वसम्पत्करं सौम्यं महापातकनाशनं प्रातरुत्थाय विप्रेन्द्रः पठेदेकाग्रमानसः तस्य नश्यन्ति विपदां रासयः सिद्धिवाप्नुयात्। इति श्री विष्णु अष्टोत्तरशतनामस्तोत्रम्। मङ्गलं भगवान् विष्णु मङ्गलं गरुडध्वज मङ्गलं पुण्डरीकाक्षो मङ्गलाय तनो हरिः।